श्रीः श्रीमदे रामानुजाय नमः श्रीमदे निगमान्तमहादेशिकाय नमः श्रीमद्भागवते दशमस्कन्दे श्रीकालीयपत्नीस्तुति श्री महादेशिकाय नमः नागपत्तिन्ययोसु न्यायोगी दण्डकृतकिल्पिषेस्मिन् तवावदारघा कलनिग्रहाय ऋपोसुदानामभिदुल्यदृष्टिः तत्सेतमं फलमेवानुशंसन् अनुग्रहोऽयं भवद कृतोहि नो दण्डो सदां ते कलु कल्मषामगा यत्कन्दसुगत्वममुष्य देहिनगा क्रोधोभिधेनोग्रग एव सम्मतगा तबसुदप्तं गिमनेन पूर्वं निरस्तमानेन च मानतेन धर्मो दवा सर्वजनानुगम्बया यतो भवां स्तु दृश्यति सर्वजीवः कस्यानुभावोऽस्य न देव विद्महे तवाङ्कृणुपरसाधिकारघ यद्वाञ्जया श्रीर्ललनाचर तभो विगायकामान् सुशिरं तृदव्रतां ना ना न नागपृष्ठं न च सार्वभौमम् न पारमेष्ठ्यं न ररसादिभत्यं न योगसिद्धि इरपुनर्भवं वाञ्जन्दि यद्वादरजप्रपन्नाः तदेष नदा तमोजने तमोजने सखां। संसारचक्रे प्रमदशरीरिनो यदि च दस्यात् विभव समक्षगां नमस्तुभ्यं भगवति पुरुषाय महात्मने भूतावासाय भूताय पराय परमात्मने निदये, ब्रह्मणे नन्दशक्तये अगुणाया विकाराय नमस्ते प्राकृदाय च कालाय कालनाभाय कालावयवसाक्षिणे विश्वाय तदुपदृष्ट्रे तत्कर्त्रे विश्वहेतवे भूतमात्रेन्द्रियप्राणमनोभू यासयात्मने त्रिकोनेनाभिमानेन कूडस्मात्मानुभूतये नमो नन्दाय सूक्ष्माय कूढस्थाय विभजिते नानाभातानुरोधाय वाश्यपाचगशक्ति तये नमः प्रमाणमूलाय कवये शास्त्रयो नये प्रवृत्ताय निवृत्ताय निगमाय नमो नमः नमः कृष्णाय रामाय वासुदेवसुधाय च निरु, दाय जातपदाम पदये नमः नमो गुणप्रदीpay गुना गुणात्मचदानयच गुणव्रद्य बलक्षाय गुणत्रष्ट्री स्वसंविते अव्याकृतविहाराय सर्वव्याकृतसिद्धये कृषिके स नमस्ते सु मुनये मूनशिलिने मुना परवरग सर्वाध्यक्षाय ते नमः अविश्वाय च तत्र तत्रष्ट्रेस्य च घेतवे त्वं ह्यस्य जन्मस्ति संयमान् प्रभो गुणैरनिहो कृतकालशक्तितृ तत्तत्त्वभावान् प्रतिबोधयन् सदघ समित चयामोग विगारे यी घसे तस यहीं में सांता है सांता उधमुढ़यो सांता प्रियास्तिक्य तुनावितु सदाम सदुच्चेते धर्म बरी स एहतः अपराद सकृत्भर्त्रा सोढव्यस्वप्रजाकृतगाः छन्दमर्हसि सान्दात्मन् मूढस्य त्वामजानतः अनुग्रग् भगवन् प्राणां त्यजति पन्नगा श्रीनाम्ना साधुशोच्यानां पदिप्राणप्रदीयतां विदेहि देहिङ्करीणामनुष्ठेयं तवाज्ञया यश्रद्धयानुतिष्ठन् वै मुच्यते सर्वतोभयात् इति श्रीकाल्यपत्नीस्तुतिः समाप्ताः सर्वं श्रीकृष्णार्पणमस्तु हडीन् रामानुजदासन् लोका समस्त सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु